रुद्राय सूररुद्राय वीररुद्राय भवरुद्राय भीमरुद्राय अतलरुद्राय वितलरुद्राय सुतलरुद्राय महातलरुद्राय सचातलरुद्राय जलातलरुद्राय पातालरुद्राय नमो नमः। ओम शिवोऽहम् ओम शिवोऽहम् रुद्रनामं भजेऽहम्। भद्राय अग्निनेत्राय घोरसंहारः सकललोकाय सर्वभूताय सत्यसाक्षात्करा। ओम शिवोऽहम् ओम शिवोऽहम् रुद्रनामं भजेऽहम्। हर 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 महादेव। सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च धूरे बधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवतराय